श्री गुरुभ्यो नमः। हरि ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षोडशं दशकम् नरनारायणावतारवर्णनम् दक्षयागवर्णनम् च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधाम् च स्वाहां हविर्भुजि सतिं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौखाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः। शक्रोथते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिह्वायमारम्। कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् भीतस्त्वयात्थ जगदे मृदुहास हाजा। भीत्यालमङ्गज वसन्त सुराङ्गणावः मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः। त्वं विस्मयेन परितस्तुवतामथैषाम् प्रादर्शयस्व परिचारक कातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जुगृहुस्त्रपयैव स्वर्वासि गर्वशमनीन् पुनरुर्वशीं ताम्। दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनयारजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्। क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षः देवप्रसादितहरादथलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनम् दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।
अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा। अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गता भूत्। अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या। दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरूक्तिनिहतः स गतो निजाम्बाम्। सापि स्वकर्म गतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस। आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते। पाते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान्। तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत् करुणार्द्रचेताः त्वद्रूपचित्रसनलीनम नमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तम् दृग्भ्यान्निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि धरेण तथादरेण तावत् विबोध विमलं प्रणुवन्तमीनम् आभाषथास्त्वमवगम्य तदीय भावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम्। इत्युच्चिषित्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभार यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनूक्त्या शान्त्या प्रसन्न हृदयाद्धनतादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वम् वातालयाधिपनिरुन्धि ममामयौघान्। इति श्रीमन्नारायणीये भुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम्।
जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् कूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताखे परमथिता दथोतुर रुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भाविभूरिवीर्यः वेनार्त्या कबलितसम्पदन्धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनुमधु दुहस्त्वम् आत्मानैयजति मखैस्त्वयि त्रिधामन् आरभ्ये शततमवाजिमेधयागे स्पर्धालुशतमख एत्यनीच वेषः हृत्वाश्वन्तव तनयात् पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मथुरिपुमैक्षथा स्वयं स्वम् तद्भक्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौखं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतधृतौ प्राचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते
पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् कदा भवत्तीर्थमिदं समागतः कवो भवत्सेवकदर्शनाधृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तव स्तवम् स्तवन् जपस्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मता ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् वत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यतेऽथिन्यगतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यताम् त्वदुक्तकालं सुखिनोऽभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते